भृत् कल्पवल्लिधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः। पूर्णपात्रीकम्बुधरो विधूतारिसमोहकः। मातुलुङ्गधरो चूतकलिकाभृत्कुठारवान्। पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्गरति कन्दर्प पश्चिमः। आमोदमोद जननः स्वप्रमोद प्रमोदनः। समेधित समृद्धः श्रीर्बुद्धिः सिद्धिः प्रवर्तकः। दत्त सौमुख्य सुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्य दुर्मुखः। विघ्नसम्पल्लतोपघ्नो नदोन्निद्रमदद्रवः। विघ्नकृन्विघ्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रप्रसन्ननयनो ज्वालिनी पालनैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारामनो मोद महाशङ्खनिधिप्रभुः। नमद्वसुमती मौळि महापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहुराश्रयः। ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवान्। ऐरावतादि सर्वाशा वारणा वरुणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः। जयो जयपरीवारो विजयो विजयावहः। अजितार्जितपादाब्जो नित्या नित्यावतंसितः। विलासिनीकृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः कामो मानवी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नളിनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्बीस्तुङ्गसशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मधुघास्थिरलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सर्वकालिकसंसिद्धिर्नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयोऽन्तरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योऽक्षयो जय्यो अनाथश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः। अनाकारोऽभिभूम्यग्निबलघ्नो Hello, Moto. महारणः। इक्षुसागरमध्यस्थो इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमुद्युतीः। इन्दीवरदलश्यामो इन्दुमण्डलदर्शनः। इन्द्रप्रिय इडाभाग इडाधाम्नेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईशघः। ईषणत्रयकल्पान्त ईहमात्रविवर्जितः। उपेन्द्र उडुपन्मौलिरुडेरकबलिप्रियः। उन्नतावन उत्तुङ्ग उदरस्त्रिदलाग्रणीः। ऊर्जस्वामज्ज्वलतमो ऊहापोह दुरापधः। ऋग्यजुस्सामसम्भूतिबुद्धिः सिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। स्वभक्तविघ्ननाशश्च मरद्विच्छक्तिलोपकृत्। विमुखार्चानाविलुप्तः श्रीर्लोता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः। ऐरं मदनमोन्मेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्य विग्रहः। सुरनागानामङ्कुशश्च सुरविद्विषमङ्कुशः। असिमस्तविनर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पो कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथको कटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः। कर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णव।